भगवद्गीता। श्रीमद्भगवद्गीता। अथ त्रयोदशोऽध्यायः। अथ त्रयोदशोऽध्यायः। श्रीभगवानुवाच। श्रीभगवानुवाच। इति क्षेत्रं तथा ज्ञानम्। इति क्षेत्रं तथा ज्ञानम्। ज्ञेयं चोक्तं समासतः। ज्ञेयं चोक्तं समासतः। मद्भक्त एतद्विज्ञाय। मद्भक्त एतद्विज्ञाय। मद्भावायोपपद्यते। मद्भावायोपपद्यते। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। क्षेत्रक्षेत्रज्ञविभागयोगो नाम। त्रयोदशोऽध्यायः। त्रयोदशोऽध्यायः।